शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शशिहितां गुरुवे तर्कसङ्ग्रहदीप्तां वन्दे गुरुं शिवं साम्बम् दक्षिणामूर्तिमव्ययं यद्वन्दनेन मन्दोऽपि विन्देत् गुरुसमानताम्। एतावत्पर्यन्तं तेजसः निरूपणम् इति जातं, तदुत्तरं वायोर्निरूपणमस्ति। रूपरहितस्पर्शवान् वायुः इत्यादिः तर्कसङ्ग्रहः। वायुं लक्षयति रूपरहितेति। आदौ किञ्चित् दीपिकां पठित्वा तदुत्तरं नीलकण्ठीं पठामः। तत्र रूपरहितत्वे सति स्पर्शवत्वम् इति तत्र वायोर्लक्षणं भवति इति न्यायबोधिन्यां ज्ञातः एव विषयः सः। आकाशादावतिव्याप्तिवारणाय स्पर्शवान् इति तदेव रूपरहितत्वमात्रोक्तौ आकाशादावतिव्याप्तिः, अतः स्पर्शवत्वमिति। पृथिव्यादावतिव्याप्तिवारणाय रूपरहितेति स्पर्शवत्वमात्रोक्तौ पृथिव्यादिचतुष्टये पृथिव्यादित्रयेति व्याप्तिः, अतः तत्र अतिव्याप्तिवारणार्थं रूपरहितत्वम् इति। तथा च रूपरहितत्वे सति स्पर्शवत्वम् इति दलद्वयात्मकं लक्षणं वायोः इति जातम्। इदानीं सद्विविधः नित्यः नित्यश्च नित्यः परमाणुरूपः नित्यः कार्यरूपः पुनस्त्रिविधः शरीरेन्द्रिय विषयभेदात् इत्यादिकं समानं। शरीरं वायुलोके इन्द्रियं स्पर्शग्राहकं त्वक् सर्वशरीरवर्ती विषयः वृक्षादिकम्पनहेतुः वायुः शरीरान्तः सञ्चारी वायुः प्राणश्च इति उक्तम्। तत्र तर्हि प्राणस्य कुत्रान्तर्भावः इति ननु प्राणस्य कुत्रान्तर्भावः इत्यतः शरीरेति। प्राणः इति प्रसिद्धः अस्ति वायुः, तर्हि तस्य कुत्रान्तर्भावः इत्याशङ्कायां शरीरेन्द्रियविषयभेदादित्यत्र विषये अन्तर्भवति इति ज्ञायते। स च एक एव प्राणः किं शरीरान्तः सञ्चारी वायुः प्राणश्च स चैकोप्युपाधिभेदात् प्राणापानादिसंज्ञां लभते इति। एकः एव प्राणः स्थानभेदात् प्राणापानादिशब्दैर्व्यवह्रियत इत्यर्थः। यथा आकाशोऽप्येक एव तथापि तस्यापि पुनः अवच्छेदकम् इति उच्यते इदम्, अथवा भेदकं भेदजनकम् इत्यपि वक्तुं शक्यते। उपाधिः इत्यपि उच्यते। तमादाय नाम उपाधिमादाय आदाय एकस्यैव पुनः अवान्तरभेदाः प्रकल्प्यन्ते तत्र तत्र। तद्वदेव प्राणः नाम कः इत्युक्तौ शरीरस्य अन्तः यः वायुः अस्ति तस्यैव प्राणः इति संज्ञा। तत्रापि पुनः शरीरस्य अन्तः अपि अनेकविधाः वायवः सन्ति। केचन वायवः अधः एव गच्छन्ति, कश्चित् वायुः भवति ऊर्ध्वगामी एव भवति, कश्चित् सर्वत्र गच्छति, कस्यचित् किं बलवत् कार्येषु तस्य उपयोगः भवति। नाम यत्किञ्चित् उपरि नाम एवं स्वीकर्तव्यम् इत्यादि, नाम बलं यत्र अपेक्षते तत्र कश्चित् वायुः कार्यं करोति। तस्य यदि तत्र सः वायुः सम्यक् नास्ति चेत् तत् कार्यम् अस्माभिः कर्तुं नैव शक्यते। तथा समानः इति कश्चित् वायुरस्ति, सः किं करोति इत्युक्तौ भुक्तस्य अन्नस्य यद् बलं विद्यते तत् सर्वत्र शरीरे सञ्चारयति, नाम सर्वत्र शरीरे स्वीकृत्य गच्छति। यदि वायौ कश्चित् क्लेशः भवति चेत् तर्हि भुक्तस्य बलं नैव, अन्नस्य बलं तावत् नैव शरीरे लभ्येत। कदाचित् पचने क्लेशः भवति, तदा कस्यचित् वायोः क्लेशवशात् तत्र पचनं सम्यक् भुक्तस्य पचनं सम्यक् न भवति। इत्येवं रीत्या एकैकस्यापि तत्रापि पुनः शरीरस्य अन्तः विद्यमानः एव वायोः स्थानम् एकं विद्यते, अपरं च कर्म क्रिया, नाम तस्यापि किञ्चिदिव कर्तव्यं किञ्चित् भवति एकैकस्य। तर्हि एवं रीत्या एतत् प्रभेदेन एकस्यापि वायोः शरीरस्य अन्तर्विद्यमानस्य
तत्र नामभेदः पुनः तत्र संज्ञाभेदः पुनः प्रकल्प्यते स्थानभेदात् कर्मभेदात् इत्यपि वक्तुं शक्यते। अत्र तु स्थानभेदादित्येव उच्यते, किन्तु कर्मभेदादित्यपि अत्र योजयितुं शक्यते। दर्शनान्तरप्रमाणं स्वीकृत्य तत्र एवं रीत्या योजयितुं शक्यते। एक एव प्राणः स्थानभेदात् प्राणापानादिशब्दैर्व्यवह्रियते इत्यर्थः जातः। एतदनन्तरं वायुः किं प्रत्यक्षः, नाम प्रत्यक्षः नाम कः, तस्य अर्थः बहिरिन्द्रियजन्यप्रत्यक्षविषयः न वा इति। प्रत्यक्षः इत्यस्य बहिरिन्द्रियजन्यप्रत्यक्षः प्रत्यक्षविषयः न वा इति तत्र मतभेदः विद्यते। नैयायिक नाम तत्र दर्शनभेदेन तत्र मतभेदः विद्यते। न्यायदर्शनानुरोधेन एवं वैशेषिकदर्शनानुरोधेन इति। न्यायदर्शनानुरोधेन विशिष्य तत्र तत्र न बहु नैव उपलभ्यते, किन्तु तेषां मते तु एवमस्ति यत् बहिरिन्द्रिय नाम त्वगिन्द्रियं बहिरिन्द्रियमेव, तेन वायोः प्रत्यक्षत्वं भवति, अतः वायुः प्रत्यक्षः इति वक्तुं शक्यते इति नैयायिकानाम् अभिमतं। वैशेषिकानां तु तथा नास्ति। स्पर्श अनुमेयः वायुः इत्येव तैरुच्यते। यत्र यत् रूपिद्रव्यं नाम यस्मिन् द्रव्ये रूपम् अस्ति तदेव बहिरिन्द्रियजन्यप्रत्यक्षविषयः। यस्मिन् रूपं नास्ति सः प्रत्यक्षः न। प्रत्यक्षः इत्यस्य बहिरिन्द्रियजन्यप्रत्यक्षविषयः इत्येव अभिप्रायः। सः प्रत्यक्षः न भवति इति वैशेषिकानां मतमस्ति। तदेव अत्र उच्यते स्पर्शानुमेयो वायुः इत्यादिना। स्पर्शेण अनुमेयः अनुमिति विषयः स्पर्शानुमेयः वायुर्भवति। स्पर्शेण वायोः अनुमानं तथा च अनुमानगम्यः वायुः कदापि सः इन्द्रियवेद्यः नैव भवितुमर्हति इति तेषाम् अभिप्रायः। तथा हि तदेव उच्यते योऽयं वायौ वाति सति, योऽयं वायौ वाति सति, यदा वायुः वाति तदा यः अनुष्णाशीतस्पर्शः उपलभ्यते, यः अनुष्णाशीतस्पर्शः उपलभ्यते नाम उष्णस्पर्शः वा भवतु शीतस्पर्शः वा भवतु, वायौ यः उपलभ्यमानः सः औपाधिकः एव। एतत् पूर्वमपि कदाचित् आगतमिति मन्ये। तथा च घर्मकाले एव औष्ण्यम् अनुभूयते, शीतकाले च शैत्यम् अनुभूयते वायौ, किन्तु साम्यावस्थायां पश्यामश्चेत् तत् अनुष्णाशीतः इत्येव भवति। अतः वायौ विद्यमानः स्पर्शः अनुष्णाशीतस्पर्शः एव। यदि अनुष्णाशीतस्पर्शः कः, सः गुणः। गुणश्चेत् तत्र आश्रयत्वेन किञ्चित् भवेदेव, यतः गुणः सर्वदा द्रव्याश्रितः भवति इति नियमः। तदाधारेण अत्र उच्यते योऽयं वायौ वाति सति अनुष्णाशीतस्पर्शः उपलभ्यते सः क्वचिदाश्रितः। सः इत्येतत् पर्यन्तं पक्षः। योऽयं वायौ वाति सति अनुष्णाशीतस्पर्शः उपलभ्यते सः, एतावत्पर्यन्तं पक्षः। सः क्वचिदाश्रितः गुणत्वात्। स्पर्शः खलु सः अतः सः गुणः, अतः गुणत्वात् इति हेतु। रूपवत्, रूपमपि क्वचिदाश्रितः क्वचिदाश्रितमेव भवति सर्वदा। तद्वदेव अयम् अनुष्णाशीतस्पर्शोऽपि। इदानीं क्वचिदाश्रितः इति क्वचिदाश्रितत्वं साधितं गुणत्वेन हेतुना। तत् क्वचित् किं भवितुमर्हति इत्युक्तौ किं न भवितुमर्हति इत्यादौ साध्यते। यथा पूर्वमपि एतादृशयुक्तिरेव एतादृशरीतिरेव तत्रापि किम् अस्माभिः दृष्टं। तत्र स च न चास्याश्रयः पृथिवी, सः आश्रयः क्वचिदाश्रितः इत्युक्तं खलु, कस्मिंश्चित् विद्यमानः इत्यर्थः। तत् यत् किञ्चित् यदस्ति आश्रयः, न चास्याश्रयः पृथिवी, पृथिवी तस्य आश्रयः भवितुं नार्हति। किमर्थम्? उद्भूतस्पर्शवत् पार्थिवस्य उद्भूतरूपवत्वनियमात्। उद्भूतस्पर्शवत् पार्थिवस्य नाम यस्मिन् पार्थिवपदार्थे स्पर्शः विद्यते तत् भवति किम्? उद्भूतस्पर्शवत् पार्थिवत् पदार्थः। तादृश पार्थिवपदार्थे
उद्भूत रूपवत्वम् इति अयं नियमः विद्यते। नाम यस्मिन् स्पर्शः, यस्मिन् पार्थिवपदार्थे स्पर्शः ज्ञायते, उद्भूतस्पर्शवत् पार्थिवपदार्थः इत्यनेन कस्य व्यवच्छेदः नाम कस्य व्यावृत्तिः कृता इत्युक्तौ अनुद्भूतस्पर्शाश्रयस्य व्यावृत्तिः कृता। तथा च अनुद्भूतस्पर्शः नाम उद्भूतस्पर्शः अनुद्भूतस्पर्शः इति पूर्वम् इन्द्रियलक्षणसमये आगतमस्ति। तथा च उद्भूतस्पर्शः एव इन्द्रियवेद्यः भवति, अनुद्भूतस्पर्शः इन्द्रियवेद्यः न भवति। तथा च पार्थिवपदार्थे यस्मिन् उद्भूतस्पर्शः विद्यते तत्र नियमेन उद्भूतरूपमस्ति। प्रकृते च वायौ वाति सति यः अनुष्णाशीतस्पर्शः उपलभ्यते तत्र यः अनुष्णाशीतस्पर्शः सः रूपेण सह न विद्यते। नाम यदा वायुः वाति तदा केवलं स्पर्शः एव अनुभूयते, तत्र किमपि द्रव्यं नैव दृश्यते। नैव दृश्यते नाम तत्र रूपं द्रव्यस्य, कस्यचित् द्रव्यस्य रूपं नैव उपलभ्यते। तर्हि तत्र अनुष्णाशीतस्पर्शस्य अनुभवः रूपेण सह नास्ति। पार्थिव पदार्थश्चेत् यदि तादृश अनुष्णाशीतस्पर्शस्य आश्रयः पृथिवी यदि स्यात् तर्हि तत्र नियमेन उद्भूतरूपमपि स्यात्। किन्तु अनुभवस्तु कथमस्ति, वायौ वाति सति इत्यादिना इत्यादि अनुभवस्तु कथमस्ति इत्युक्तौ रूपं नैव दृश्यते, केवल स्पर्शः एव अनुभूयते इत्यस्ति। अतः तदाधारेण प्रकृते उद्भूतरूपवत्वम् अस्ति नियमः कदा उद्भूतस्पर्शवत् पार्थिवपदार्थस्य इत्यतः। प्रकृते च उद्भूतस्पर्शः उद्भूतरूपं नैव अनुभूयते, नैव दृश्यते इत्यतः, नैव प्रत्यक्षीक्रियते इत्यतः तदाश्रयः पृथिवी न भवितुमर्हति इति जातम्। अनन्तरं न जलतेजसि आश्रयः, सः आश्रयः पदार्थः जलं वा तेजः वा नैव भवितुमर्हति। किमर्थम्? अनुष्णाशीतस्पर्शवत्वाद्। योऽयं वायौ वाति सति अनुष्णाशीतस्पर्शः यः इत्युक्तं। यः अनुष्णाशीतस्पर्शः उपलभ्यते इति खलु उक्तम्। अनुष्णाशीतस्पर्शः उपलभ्यते वायुः यदा वाति नियमेन। किन्तु जलतेजसी जले तावत् जलं यदि स्यात् तर्हि शीतस्पर्शः एव अनुभूयेत, तेजः यदि स्यात् तर्हि उष्णस्पर्शः एव नियमेन अनुभूयेत। किन्तु तथा द्वयमपि नैव अनुभूयते। तत्र नियमतः तावत् विचारे सति तु उष्णस्पर्शः वा शीतस्पर्शः वा वायोः किं वायुः यदा वाति यः उपलभ्यमानः उष्णस्पर्शः वा भवतु शीतस्पर्शः वा भवतु सः औपाधिकः इति विचारेण ज्ञायते। तर्हि अन्त्यतो गत्वा तत्र परिशेषन्यायेन अनुष्णाशीतस्पर्शः एव भवितुमर्हति। तथा च जलतेजसी चेत् तस्य आश्रयः जलं वा अथवा तेजः वा इत्याशयः वा इत्येव विकल्पेन स्यात् तर्हि तत्र अनुष्णाशीतस्पर्शस्य उपलब्धिः नैव स्यात्। किन्तु अनुष्णाशीतस्पर्शः उपलभ्यते इत्यतः तत्र आश्रयः जलं वा तेजः वा न भवितुमर्हति इति जातम्। अनुष्णाशीतस्पर्शवत्वात् जातं। तदनन्तरं न विभुचतुष्टयं। विभुचतुष्टयं नाम आकाशकालदिगात्मानः। आकाशकालदिगात्मानः। इदं विभुचतुष्टयमपि नैव भवितुमर्हति। किमर्थं? सर्वत्रोपलब्धिप्रसङ्गात्। यदि विभुपदार्थः स्यात् अयं पदार्थः आश्रयः वायोः नाम तत्र स्पर्शः यदा यः अनुभूयते तस्य आश्रयः यदि विभुपदार्थः स्यात् तर्हि सर्वत्र उपलब्धिः तस्य स्यात्। किन्तु सर्वत्र उपलब्धिस्तु नैव अस्ति। कदाचिदेव क्वचिदेव वायोः तत्र वायुः यदा वाति अनुष्णाशीतस्पर्शः अनुभूयते। सर्वत्र सर्वदा अनुष्णाशीतस्पर्शः अनुभूयते इति नास्ति नियमः। अतः अत्र विभुचतुष्टयमपि नैव भवितुमर्हति जातम्। अन्ते विद्यमानः अवशिष्टः कः? मनः। न मनः अपि। किमर्थं? परमाणुस्पर्शस्यातीन्द्रियत्वात्। मनः किं परिमाणम् इत्युक्तौ मनः परमाणुपरिमाणम् इति उक्तं। नाम परमाणुरूपं खलु मनः। तर्हि यदि आश्रयः अस्य आश्रयः अनुष्णाशीतस्पर्शस्य आश्रयः यदि मनः स्यात् तर्हि तस्य अनुष्णाशीतस्पर्शस्य उपलब्धिरेव न स्यात्। इन्द्रियवेद्यत्वमेव नाम इन्द्रियेण तस्य ज्ञानमेव न स्यात् इत्यतः प्रकृते तत्र मनः अपि तत्र
नैव भवितुमर्हति इत्यतः अन्त्यतो गत्वा अवशिष्टं द्रव्यं किम् इत्युक्तौ वायुः। तर्हि एवं रूपेण क्रमेण वायुव्यतिरिक्तानि द्रव्याणि तादृशस्पर्शस्य आश्रयाणि न भवितुमर्हन्ति इति साधितम्। अतः तच्च क्वचित् वायुरेव। किमर्थं अन्येषाम् असम्भवः एव तत्र हेतुर्भवितुमर्हति इति तस्मात् यः प्रतीयमानस्पर्शः स्पर्शाश्रयः सः वायुः। यः प्रतीयमानस्पर्शस्य आश्रयः सः वायुः इति परिशेषन्यायेन साधितमिदम्। तर्हि इदानीम् आशंका भवति, भवता तु स्पर्शानुमेयः गुणत्वात् अयं क्वचिदाश्रितः इत्यादिना तत्र क्वचिच्च वायुर्भवति इति वायोः अनुमेयत्वं नाम अनुमानविषयत्वम् अनुमानगम्यत्वम् इति साधितमस्ति। किन्तु मया अनुमानप्रमाणेनैव अयं बहिरीन्द्रियप्रत्यक्षविषयः इति साध्यते। कथम् इति चेत् ननु वायुः प्रत्यक्षः प्रत्यक्षस्पर्शाश्रयत्वात् घटवत् इति मया तत्र साध्यते। प्रत्यक्षः नाम बहिरीन्द्रियजन्यप्रत्यक्षविषयः। वायुः बहिरीन्द्रियजन्यप्रत्यक्षविषयः। किमर्थम्? उद्भूतस्पर्शाश्रयत्वात् प्रत्यक्षस्पर्शाश्रयत्वात् प्रत्यक्षस्पर्शाश्रयत्वात् इति हेतुः। प्रत्यक्षस्पर्शाश्रयत्वं नाम प्रत्यक्षविषयीभूत नाम इन्द्रियजन्यप्रत्यक्षविषयीभूतस्पर्शाश्रयत्वात् घटवति। यथा घटे स्पर्शः अनुभूयते वा न वा नाम प्रत्यक्षविषयो भवति वा न वा भवति। अतः प्रत्यक्षस्पर्शाश्रयत्वं घटे अस्ति। स च घटः प्रत्यक्षः बहिरीन्द्रियजन्यप्रत्यक्षविषयः। तद्वदेव प्रकृतेऽपि प्रत्यक्षस्पर्शाश्रयत्वं वायौ अस्ति। अतः वायुरपि प्रत्यक्षः बहिरीन्द्रियजन्यप्रत्यक्षविषयः भवितुमर्हति इति मया अनुमानप्रमाणेनैव वायोः प्रत्यक्षत्वं साध्यते बहिरीन्द्रियजन्यप्रत्यक्षविषयत्वं साध्यते इति उच्यते। इदानीम् अत्र हेत्वाभासस्य उद्भावनं क्रियते। इदानीं पूर्वं तस्य परिचयः हेत्वाभासानां परिचयः न्यायबोधिन्यां जातः। तत्र इदानीम् उपाधिः इति आसीत्। तत्र उपाधिः सोपाधिकः व्याप्यत्वासिद्धः इति पूर्वमासीत्। किञ्चिदिव तत् पठितं। तदत्र अपेक्षते। साध्यव्यापकत्वे सति साधनाव्यापकत्वम् उपाधित्वम् इति उक्तं तत्र। तदेव प्रकृते किञ्चिदिव अपेक्षते। तर्हि अत्र किमुक्तं? साध्यं किं? प्रत्यक्षः नाम बहिरीन्द्रियजन्यप्रत्यक्षविषयत्वं साध्यं। हेतुः कः? प्रत्यक्षस्पर्शाश्रयत्वात् इति हेतुः। प्रत्यक्षस्पर्शाश्रयत्वं हेतुः। इदानीम् एतादृश अवस्थायाम् उच्यते किम्? उपाधिः कः? उद्भूतरूपस्य उपाधित्वात्। उद्भूतरूपवत्वम् उपाधिः। यथा तत्र धूमवान् वह्नेः इत्यत्र आर्द्रेन्धनसंयोगः उपाधिः इति उक्तम्। साध्यव्यापकत्वे सति साधनाव्यापकत्वम् उपाधित्वम्। धूमवान् वह्नेः यत्र यत्र धूमः तत्र आर्द्रेन्धनसंयोगः इति साध्यव्यापकता। यत्र वह्निः तत्र आर्द्रेन्धनसंयोगो नास्ति। अयोगोलके आर्द्रेन्धनसंयोगः भावादिति साधनाव्यापकत्वम्। साध्यव्यापकत्वे सति साधनाव्यापकत्वात् उपाधिः। कः उपाधिः? तत्र आर्द्रेन्धनसंयोगः उपाधिः। सोपाधिकत्वात् तत्र हेतुः व्याप्यत्वासिद्धः इति तत्र उक्तं। तद्वत् इदानीं प्रकृतेऽपि साध्यव्यापकत्वं साधनाव्यापकत्वम् इति द्वयमपि प्रकृते अस्ति वा न वा इति चिन्तनीयम्। साध्यं किं प्रकृते उक्तं? प्रत्यक्ष नाम बहिरीन्द्रियजन्यप्रत्यक्षविषयत्वम्। अत्र केवलं बहिरीन्द्रियजन्यप्रत्यक्षविषयत्वं व्यापकत्वम् उद्भूतरूपवत्वे इति नैव सम्भवति। किमर्थम् इत्युक्तौ प्रत्यक्ष बहिरीन्द्रियजन्यप्रत्यक्षविषयत्वम् इदं रूपे अपि नाम गुणेषु अपि विद्यते। द्रव्ये इव गुणे अपि विद्यते खलु। तत्र पुनः गुणः नास्ति खलु। गुणे गुणानङ्गीकारात् इति अस्ति खलु। नाम उद्भूतस्पर्शे अपि बहिरीन्द्रियजन्यप्रत्यक्षविषयत्वम् अस्ति। तत्र उद्भूतरूपं नास्ति। अतः यत्र यत्र साध्यं तत्र तत्र उपाधिः इति नैव नाम प्रकृते साध्यव्यापकत्वम् इदं न सम्भवति। अतः प्रकृते स च उपाधिः पुनस्त्रिविधः इति अत्रैव अस्मिन्नेव दीपिकायामेव अग्रे पुनः निरूपयिष्यते। अत्र अतः पक्षतावच्छेदक साध्यव्यापकत्वम् इति किञ्चिदिव अत्र उच्यते। पक्षधर्मावच्छिन्न साध्यव्यापकत्वम् इति तत्र एकः
अंशः नाम एकः तस्य विभागः उपाधौ एव कश्चन विशेषः सः। तर्हि प्रकृते पक्षः कः वायुः इति खलु उक्तं। वायुः प्रत्यक्षः प्रत्यक्षस्पर्शाश्रयत्वात् इत्युक्तं। तर्हि पक्षे विद्यमानः कश्चन धर्मः प्रकृते गृह्यते। सः कः इत्युक्तौ द्रव्यत्वं। वायुः द्रव्यमेव खलु, अतः द्रव्यत्वम् इति स्वीक्रियते। तथा च द्रव्यत्वे सति नाम द्रव्यत्वे सति प्रकृते यत् साध्यं तद्व्यापकत्वम् उपाधित्वेन अभिप्रेते अस्ति वा न वा इति प्रकृते चिन्त्यते। तर्हि तथा सति कथं भवति? द्रव्यत्वे सति बहिरिन्द्रियजन्य प्रत्यक्ष विषयत्वं यत्र यत्र तत्र उद्भूतरूपवत्वम् अस्ति वा न वा इति चिन्तनीयं। तर्हि द्रव्यत्वे सति इति यदा उच्यते तदा साध्यस्य अधिकरणं केवलं द्रव्यमेव भवति। यदि द्रव्यत्वे सति इति न स्यात् तर्हि द्रव्यमिव गुणः अपि भवितुमर्हति। गुणे गुणस्य अनङ्गीकारात् तत्र साध्यस्य अधिकरणे उपाधित्वेन अभिमतं नास्ति इत्यतः साध्यसमानाधिकरणात्यन्ताभाव प्रतियोगित्वमेव उपाधित्वेन अभिप्रेते आगच्छति, न तु अप्रतियोगित्वरूपं व्यापकत्वं साध्यव्यापकत्वम् इति इत्यतः प्रकृते द्रव्यत्वे सति इति निवेशितं। तर्हि द्रव्यत्वे सति बहिरिन्द्रियजन्य प्रत्यक्ष विषयत्वं यत्र तत्र उद्भूतरूपवत्वम् इति अस्ति। किमर्थं? द्रव्यत्वे सति बहिरिन्द्रियजन्य प्रत्यक्ष विषयत्वं घटादिषु तत्र उद्भूतरूपवत्वम् अस्ति। एवं यत्र यत्र प्रत्यक्ष स्पर्शाश्रयत्वं तत्र उद्भूतरूपवत्वम् इति नास्ति नियमः। किमर्थं? वायौ प्रत्यक्ष स्पर्शाश्रयत्वम् अस्ति। प्रत्यक्ष स्पर्शाश्रयत्वं वायौ अस्ति। प्रत्यक्षः एव खलु स्पर्शः वायौ विद्यमानः। तर्हि प्रत्यक्ष स्पर्शाश्रयत्वं वायौ अस्ति, तत्र उद्भूतरूपवत्वं नास्ति इत्यतः साधन अव्यापकत्वं इदानीं पक्षधर्मावच्छिन्न साध्यव्यापकत्वे सति साधन अव्यापकत्वात् उद्भूतरूपवत्वम् इति अत्र उपाधिर्भवति। सोपाधिकत्वात् इदानीं किं यो यद्व्यापक व्यभिचारी सतद्व्यभिचारी इति नियमेन तत्र सोपाधिकत्वेन अत्र हेतोः दुष्टत्वम् इत्यतः अयं हेतुः दुष्टः। प्रत्यक्षस्पर्शाश्रयत्वादिति हेतुः दुष्टः। अतः तेन हेतुना वायोः बहिरिन्द्रियजन्य प्रत्यक्ष विषयत्वं साधयितुं नैव शक्यते इति सिद्ध्यति इति उच्यते। तर्हि बहिरिन्द्रियजन्य यत्र यत्र द्रव्यत्वे सति बहिरिन्द्रियजन्य प्रत्यक्ष विषयत्वं तत्रोद्भूतरूपवत्वम् इति साध्यव्यापकत्वं पक्षे साधन अव्यापकत्वं। पक्षे नाम प्रकृते पक्षः कः? वायुः। पक्षे नाम पक्षान्तर्भावेण इत्याशयः। तथा च यत्र यत्र साधनं पक्षे वायौ तत्र उद्भूतरूपवत्वम् इति नास्ति इत्यतः साधन अव्यापकत्वम् उद्भूतरूपवत्वे सिद्ध्यति इत्यतः उद्भूतरूपवत्वम् उपाधिः सोपाधिकत्वात् प्रत्यक्षस्पर्शाश्रयत्वरूपहेतुः दुष्टः। तेन हेतुना नैव साधयितुं शक्यते इति जातम्। तर्हि एवं रीत्या चेत् साध्यते। तर्हि इदानीं प्रश्नः तस्य न चैवं तप्तवारिस्थतेजसः अप्रत्यक्षत्वापत्तिः। तर्हि एवं रीत्या चेत् तद्भवतां कः नियमः इति जातं? यत्र उद्भूतरूपमस्ति तदेव द्रव्यं बहिरिन्द्रियजन्य प्रत्यक्ष विषयः भवितुमर्हति इति खलु उक्तं। वायौ उद्भूतरूपं नास्ति इत्यतः नैव तत्प्रत्यक्ष विषयः इति उच्यते। तर्हि तथा चेत् तप्तवारी नाम तप्तजलमस्ति, उष्णजलमस्ति। उष्णं यद् जलमस्ति तत्र यद् औष्ण्यम् अनुभूयते तत् किम्? इदानीं तत्र एवं सति तद् औष्ण्यं कुत्र विद्यमानम् इति चेत् तेजसि विद्यमानम् इति खलु उच्यते। तर्हि तेजसि विद्यमानं तद् औष्ण्यम् इदानीं किं जातं? तत्र रूपं नैव ज्ञायते खलु उष्णजले। रूपं तेजसः रूपं नैव ज्ञायते, केवलं स्पर्शः एव ज्ञायते चेत् तर्हि तप्त जलस्थ तेजसः अप्रत्यक्षत्वं स्यात्। तर्हि तस्य सः तत् प्रत्यक्षं नास्ति इति वक्तव्यं स्यात् इति भवति खलु इति चेत् इष्टापत्तिः। इष्टमेव अस्माकं यत्र यत्र रूपं नास्ति द्रव्ये तद्द्रव्यं प्रत्यक्ष विषयः न भवितुमर्हति इत्येव नियमः। तत् तप्तवारिस्थजल तेजः एव भवतु अथवा वायुर्वा भवतु, यदि तत्र उद्भूतरूपम् अस्ति न वा इत्येव विचारणीयम्।
यदि नास्ति तर्हि तत् प्रत्यक्षं न भवितुमर्हति इत्येव प्रकृतेः नियमः इति उच्यते। न चैवं तत्त्ववारिस्थतेजसः अप्रत्यक्षत्वापत्तिः इष्टत्वात् इष्यते एव, अतः तत्र अस्माकं क्लेशः नास्ति। तस्मात् रूपरहितत्वात् वायुः अप्रत्यक्षः, रूपरहितत्वात् रूपं नास्ति इत्यतः वायुः प्रत्यक्षः नैव भवितुम् अर्हति इत्येव सिद्धान्तः। इदानीं तत्र नीलकण्ठीं पश्यामः। शरीरेति तथा च प्राणस्य विषये अन्तर्भावः इति भावः तदेव उच्यते। कुत्र अन्तर्भावः प्राणस्य इत्युक्तौ विषये अन्तर्भावः। स्थानभेदात् हृदि प्राणः इत्यादि कोश इत्यादि कोशोक्तस्थानभेदात् तदेव स्थानभेदात् एकस्यैव वायोः किं संज्ञाभेदः इति उक्तं खलु। हृदि प्राणो गुदेपानः समानो नाभिसंस्थितः उदानः कंठदेशस्थो वायु सर्वशरीरकः वा एवं श्रूयते खलु इदानीं? तर्हि तदेव उच्यते तत्र कोशवाक्यमेव तत्र प्रमाणं नाम हृदि प्राणो गुदेपानः समानो नाभिसंस्थितः उदानः कंठदेशस्थो व्यानः सर्वशरीरकः इति तत्र अमरकोशवाक्यमस्ति खलु। तदत्र प्रमाणमिति स्थानभेदादित्यस्य। स्वमतं दर्शयति स्पर्शानुमेयः। स्वमतं नाम प्रकृते वैशेषिकमतानुरोधेन अत्र निरूपणं क्रियते इत्याशयः। तदेव स्वमतं ग्रन्थकर्तृमतं तदेव इति उच्यते। स्पर्शानुमेयः इति अस्य उपलभ्यमानस्पर्शस्याश्रयः पृथिवी न चेत्यन्वयः तदेव उच्यते। न चास्याश्रयः पृथिवी इति वाक्यस्य अन्वयं दर्शयन्ति। स्पर्शान् किम् उपलभ्यमानस्पर्शस्याश्रयः पृथिवी न च न भवितुम् अर्हति इत्यर्थः इति। एवं विभुचतुष्टयमपि न विभुचतुष्टयमिति इदम् आकाशादि प्रत्येक भेद साधनाभिप्रायेण तदेहि तदेव तेन न विभुचतुष्टयमित्यनेन प्रत्येकं न आकाशः न वायु न कालः न दिक् न आत्मा इति तत्र पृथक् पृथक्तया एकः एकेनैव हेतुना सर्वत्रोपलब्धिप्रसङ्गादित्यनेनैव हेतुना तत्र नैव अन्तर्भवति इति उच्यते इति आशयः इति। सर्वत्रोपलब्धिप्रसङ्गादिति स्पर्शस्येत्यादि आकाशादीनां विभुत्वादिति भावः तदेव उच्यते। आकाशादीनां विभुत्वात् स्पर्शस्य सर्वत्रोपलब्धिप्रसङ्गात् उपसर्व कस्य सर्वत्रोपलब्धिप्रसङ्गः स्पर्शस्य सर्वत्रोपलब्धिप्रसङ्गः इति अभिप्रायः। आकाशादीनां विभुत्वात् प्रत्यक्षः तदेव उच्यते। इदानीं ननु वायुः प्रत्यक्षः प्रत्यक्षस्पर्शाश्रयत्वादित्यत्र प्रत्यक्षः इत्यस्य कोऽर्थः बहिरिन्द्रियजन्य प्रत्यक्ष विषयः इत्यर्थः। बहिरिन्द्रियजन्य प्रत्यक्ष विषयः इति तस्य अर्थः विज्ञेयः। इदानीम् अनुद्भूतस्पर्शाश्रये त्वगिन्द्रिये व्यभिचारवारणाय प्रत्यक्षेति तदेव उच्यते। अत्र प्रत्यक्षस्पर्शाश्रयत्वात् इति किमर्थम् उक्तम्? स्पर्शाश्रयत्वात् इत्येतावदेव हेतुः भवितुमर्हति खलु इति चेत् स्पर्शः द्विविधः उद्भूतः अनुद्भूतः। अनुद्भूतस्पर्शः कुत्र विद्यते इत्युक्तौ त्वगिन्द्रिये विद्यते। तत् पूर्वम् इन्द्रियलक्षणे ज्ञातम्। इन्द्रियलक्षणे अतएव किं तत्र इन्द्रियेषु कीदृशगुणाः विद्यन्ते इत्युक्तौ अनुद्भूतगुणाः विद्यन्ते इति उक्तं पूर्वम्। तर्हि स्पर्शाश्रयत्वं केवलं हेतुः भवति चेत् तर्हि किं भवति? स्पर्शाश्रयत्वं कुत्र अस्ति? त्वगिन्द्रिये अपि अस्ति। स्पर्शः त्वगिन्द्रियेऽपि अस्ति, किन्तु तत्र बहिरिन्द्रियजन्यप्रत्यक्षविषयत्वम् अस्ति वा? त्वगिन्द्रियं किम् ऐन्द्रियं न भवति खलु। तर्हि साध्याभाववति बहिरिन्द्रियजन्यप्रत्यक्षविषयत्वाभाववति त्वगिन्द्रिये स्पर्शाश्रयत्वरूपहेतोः विद्यमानत्वात् सः हेतुः व्यभिचारी भवति। अतः तत्र व्यभिचारवारणाय प्रत्यक्षस्पर्शाश्रयत्वात् इति तत्र निवेशितम् इति उच्यते।
तथा च हेतौ हेतावुपाधिः तदेव उच्यते। तर्हि सोपाधिकः हेतुः सः जातः उद्भूतरूपवत्वम् उपाधिः इति जातम्। तथा च हेतावुपाधेर्व्यभिचारेण साध्यव्यभिचारोन्नयन सम्भवात् तदेव उच्यते। किमत्र यो यद्व्यापकव्यभिचारी स तद्व्यभिचारी इति नियमम् अनुसृत्य इदानीं यद्व्यापकस्य व्यभिचारी प्रकृतहेतुः प्रकृतसाध्यस्य व्यापकीभूत उपाधेः व्यभिचारी भवति इत्यतः सः हेतुः प्रकृतसाध्यस्यापि व्यभिचारी भवति इति अनेनैव उपाधिज्ञानेन एवमेव प्रतिबन्धः भवति। अनुमिति कारणस्य प्रतिबन्धः भवति। व्याप्तिज्ञानस्य प्रतिबन्धः व्यभिचारज्ञानेन भवति। व्यभिचारोन्नायकतया इति तदेव उच्यते अत्र। हेता उपाधिव्यभिचारेण इदानीं हेतौ उपाधिव्यभिचारः नाम कः? साधना अव्यापकत्वं खलु उपाधित्वेन अभिप्रेते वक्तव्यं। साधन अव्यापकत्वम् उपाधौ चेत् उपाधिव्यभिचारी साधनं भवति इत्याशयः। तर्हि हेतौ उपाधिव्यभिचारेण साध्यव्यभिचार उन्नायकतया साध्यव्यभिचारस्य ज्ञानम् अनेन भवति। कथं भवति? यो यद्व्यापकव्यभिचारी स तद्व्यभिचारी इति नियमानुरोधेन भवति। अतः न प्रत्यक्षत्वसिद्धिः। तथा च किं भवति? अयं हेतुः सोपाधिकः, अतः दुष्टः हेतुः। अनेन हेतुना प्रत्यक्षत्वं नैव साधयितुं शक्यते इति न प्रत्यक्षत्वसिद्धिरिति भावः। ननु तादृशप्रत्यक्षत्वस्य गुणादावपि सत्रेण तदेव उच्यते। अत्र द्रव्यत्वे सति बहिरिन्द्रियजन्यप्रत्यक्षविषयत्वव्यापकत्वं नाम यत्र यत्र द्रव्यत्वे सति बहिरिन्द्रियजन्यप्रत्यक्षविषयत्वम् इति पक्षधर्मावच्छिन्नसाध्यव्यापकत्वम् इति किमर्थं स्वीकर्तव्यम् इत्यस्य उच्यते। पूर्वं मयापि उक्तं बहिरिन्द्रियजन्यप्रत्यक्षविषयत्वं गुणेऽप्यस्ति। तत्र पुनः गुणः उद्भूतरूपं नैव सम्भवति इत्यतः साध्यव्यापकत्वमेव न सम्भवति इति खलु उक्तं। तदेव प्रकृतेऽपि भवति। ननु तादृशप्रत्यक्षत्वस्य नाम बहिरिन्द्रियजन्यप्रत्यक्षत्वस्य नाम प्रत्यक्षविषयत्वस्य गुणादावपि सत्त्वेन गुणेऽपि तद्विद्यते। तत्र उद्भूतरूप अभावेन गुणे गुणानङ्गीकारात् तत्र उद्भूतरूप अभावेन साध्य अव्यापकत्वात् साध्यव्यापकत्वं नैव सिद्ध्यति इत्यतः साध्यव्यापकत्वे सत् साधनाव्यापकत्वं खलु उपाधित्वम्। इदानीं साध्यव्यापकत्वमेव न सम्भवति इत्यतः साध्य अव्यापकत्वात् कथं तस्य उपाधित्वम् उद्भूतरूपवत्वस्य न सम्भवति खलु इत्यत आह यत्रेति। तथा च पक्षधर्मावच्छिन्न साध्यव्यापकोऽयमुपाधिरिति भावः। तथा च पक्षधर्मावच्छिन्न साध्यव्यापकत्वे सत् साधनाव्यापकत्वं प्रकृते तादृश उपाधिः प्रकृते गृहीता। अतः तादृश उपाधित्वं तु उद्भूतरूपवत्वे सम्भवति इति उच्यते। एवं प्रत्यक्षस्पर्शाश्रयस्यापि उद्भूतरूप अभावेन प्रत्यक्षत्व अनङ्गीकारः तदेव उच्यते। एवं तथा च किं जातं? प्रत्यक्षस्पर्शाश्रयस्यापि वायोः उद्भूतरूप अभावेन सः अपि अप्रत्यक्षः एव। प्रत्यक्षत्व अनङ्गीकारेण किं भवति? अप्रत्यक्षत्वापत्तिरिति उद्भूतरूपाभावादिति भावः। तदेव उच्यते। उद्भूतरूपाभावात् तस्य अप्रत्यक्षत्वम् इष्यते एव। तप्तवारिस्थ किं तेजसः अप्रत्यक्षत्वम् उद्भूतरूपाभावात् इष्यते एव इति एतावत्पर्यन्तं वायोर्निरूपणं जातं। तर्हि अन्ततो गत्वा अत्र किं विज्ञेयम् इत्युक्तौ इदं वैशेषिकमतानुरोधेन प्रकृते अस्य वायुः अप्रत्यक्षः इत्यादिकं निरूपितमस्ति। तर्हि तन्मतानुरोधेन यस्य द्रव्यस्य उद्भूतरूपं विद्यते तदेव द्रव्यं प्रत्यक्षं भवति, अन्यत् सर्वमपि अप्रत्यक्षम् इति तस्य आशयः इति ज्ञायते। अत्रैव समापयामः। प्रश्नाः सन्ति चेत् पृच्छन्तु।